धन्यवादः सर्वं कुशलम् अहं कुशली अस्मि भवत् कुत्र वर्तन्ते अहं गृहे इदानीं वर्ते अहं युक्रेन् देशे वसामि आम् तदेव तदेव तत्र तत्र तत्रापि पृच्छा आसीत् किं किं कतरत् राष्ट्रं भवान् तत्र निवसति युक्रेन् आम् युक्रेन् युक्रेन् देशे वसामि आम् युक्रेन् देशे एके भ्रातरः आसन् ते तत्रत्य तत्र चिकित्सापद्धतिम् अधीत्य अत्र आगतवन्तः प्रायेण ओ सुन्दरं मम सख्युः भ्राता ओ सुन्दरम् आम् तत् अत्र युक्रेन् देशे विश्वविद्यालये बहवः भारतीयाः चिकित्साविषये अध्ययनं कुर्वन्ति आम् एतत् कदाचित् अहं नगरं गत्वा पश्यामि एतादृशा सङ्ख्या भारतीयजनान् एतादृशा सङ्ख्या तदहं चिन्तयामि ओ अहं युक्रेन् देशे अथवा भारतदेशे कथञ्चित् आगतवान् परन्तु धन्यवादः गुरूणां कृपया भवादृशानां कृपया अति एतत् सर्वं प्रचलति न न प्रोत्साहनं प्रोत्साहनं भवान् भवत्पक्षतः मम प्रोत्साहनम् अधिकं प्राप्तम् अहं यद्यापि भवतः रचितानि श्लोकानि पश्यामि अथवा कदाचित् काव्यसम्मेलने सुन्दरमधुरं रम्यं ध्वनिं भवदीयं शृणोमि तत् तदनन्तरं मम हृदये मम हृदयं प्रस्फुरति इच्छा अपि किमपि स्रष्टुं किमपि लिखितुं तद् अत एव अतीव अहम् अतीव प्रीणामि भवान् यत् भवान् यत् करोति यत् सर्जनं करोति काव्यविषये तद् अहम् अतीव प्रीणामि कदाचित् न सर्वम् अवगच्छामि यतोहि बहु उत्कृष्ट गिरा भवान् लिखति परन्तु उत्कृष्टतया लिख्यते परं तत्र हिन्द्यामपि क्वचित् क्वचित् तत्र अहं लिखामि येन सामान्यतया भवतु इति तदर्थं भाषानुवादः प्रायेण आमुखपटले दीयते आप्शन् मध्ये भवति भाषानुवादाय तेन लब्धुं शक्यते तस्यार्थः शब्दस्य यः शब्दः भवता न ज्ञातः तस्यार्थः तेन माध्यमेन लब्धुं शक्यः भवति वाट्साप् इत्युक्ते किं वाट्साप् अहं न ज्ञातवान् इदानीं नैव भाषानुवादः तत्र आमुखपटले वर्तते न वा आम् अवश्यम् अवश्यं परन्तु हिन्दीं न जानामि किञ्चित् नैव हिन्द्याः भाषानुवादमपि भवति यदा संस्कृतेन विलिख्य संस्कृतेन विलिख्य तस्य भाषानुवादः हिन्द्यां कृतः हिन्द्याः भाषानुवादं भवान् पुनः स्वकीयायां भाषायां करोतु अवगच्छामि एतत् सम्भव्यते आम् एतत् परन्तु अहं तत् न कृतवान् परन्तु आम् अवश्यं हिन्दीतः तत् अनुवादं रूस् भाषां कर्तुं शक्यते चिन्तयामि आम् अहं तु चिन्तयामि किं नाम भवतः यत् काव्यं तत् अहं कथञ्चित् आविष्कारणं कर्तुं रूस् भाषया शक् इच्छामि अनुवादं कर्तुं सानुवादम् आविष्कर्तुं अथवा कदाचित् नीतिपरकाणि अपि तत्र काव्यानि वर्तन्ते भक्तिपरकाणि अपि काव्यानि वर्तन्ते यथा रुचि भवान् गृह्णातु नास्ति चिन्ता आमां परन्तु तत्र कः विशेषः अस्ति भवान् तत् केवलं स्थापयति अमुखपटले एतत् कश्चन कोश कश्चन किं नाम कश्चन मञ्जूषा अथवा फैल् वर्तते
यत् भवान् स्वकीय सृष्टानि एकत्रीकृत्य यत्र आम् स्थापितं स्यात् आमामामाम् एतत् अवश्यं तदकमत् सकाशे किमपि नास्ति यत्किमपि वर्तते तत् फेस्बुक् एव वर्तते मया किमपि अधुना यावत् करणं कृतमस्ति ओ किमर्थं भवान् एतत् तु किं नाम एतत् निधि वर्तते अस्मात् कृते तत् भवद्वचांसि प्रत्येक श्लोकः तत् सम्पत् संस्कृति संस्कृतसम्पत् वर्तते तदवश्यं प्र अन्येषु भाषासु प्रकाशनीयं यदा मनसि इच्छा अथवा चेष्टा जागर्ति तदा अहं पुस्तकाय अपि प्रयते परम् अधुना नास्ति तावान् श्रमः अथवा श्रमस्य अवकाशः अधुना तावान् न वर्तते अतः समयाभावः भवतु वा अधुना चेष्टाभावः भवतु वा अथवा भवतु इच्छाभावः भवतु वा तेन कारणेन तदर्थं न प्रयते अहं यतोहि प्रयतिष्ये परम् अधुना न प्रयते अहं समयाभावः एकैकं शब्दम् आदाय एकैकं भावं वा आदाय तत्र विलिख्य तत्र स्थापनीयमस्ति पुस्तके पुस्तकनिर्माणमपि कर्तव्यमस्ति परम् अधुना न यदा समयः आगमिष्यति तदा स्वतः एव प्रेरणा जागर्ति एव मनसि तदा अस्तु परन्तु भवान् तु दूरभाषं किं भवते यथा रोचते भवान् तेषां सङ्कलनं कृत्वा भाषानुवादेन अनूदितुं शक्नोति अस्तु अस्तु परन्तु वदामि किं भवान् तु दूरभाषम् उपयोगं करोति भवतः समीचीनदूरभाषा चिन्तयामि अस्ति तत्र एप् किमपि नोट्स् अथवा वर्ड् एप् स्थापित मया एवं प्रकारेण न लिख्यते मनसि कोऽपि भावः जागर्ति चेत् अहं तत्क्षणमेव तत्र फेस्बुक् मध्ये गत्वा लिखामि विलिख्य स्थापयामि अहं तत्र नोट्स् किमपि न करोमि यदा भावना जागर्ति तदैव अहं लिखामि अहो अद्भुतं तर्हि भवान् एतादृशानि श्लोकानि बहु शीघ्रं लिखति वा कियत् कालः यदा द्वित्रिनिमेषान् द्वित्रिनिमेषे एकः श्लोकः निर्मीयते मया प्रायेण वा वा अद्भुतम् अद्भुतम् एतत् किं नाम मम संस्कृतशब्दकोशे नास्ति शब्दान् प्रकाशयितुम् इट्स् रियलि अमेजिङ्ग् ऐ केनाट् से अध्ययनं कर्तव्यम् आदौ व्याकरणम् अनुसृत्य पठतु ततः काव्यशास्त्राणि पठतु तेन शीघ्रमेव भविष्यति एकवर्षं यावत् केवलं व्याकरणं पठतु काव्यं मा पठतु व्याकरणम् एकैकम् अंशं पठतु आदौ तेन भाषाशुद्धिः भवति कथं प्रयोगः कस्य शब्दस्य कुत्र च कर्तव्यः इति निर्देशः भवति व्याकरणेन ततः व्याकरणम् अधीत्य पुनः काव्यशास्त्राणि पठतु कथं कथं कविना प्रयोगः क्रियते के नूतनशब्दाः तत्र समायाताः इत्यादि सम्यक् विश्लिष्य पुनः काव्यनिर्माणम् परन्तु अहं इदानीन्तनकाले यावत् अहं सप्तवर्षाणि पठामि संस्कृतं व्याकरणं पठामि अपठयामि अपि परन्तु इतोपि मम श्लोकरचनाय किं त्रिंशत् अथवा चत्वारिंशत् निमेष अपेक्षते समीचीनतया सर्वं ग्रथितुं सर्वं परीक्षं कर्तुं प्रत्येकशब्दस्य परीक्षं तत् न तत् यथा भवान् वदति तत् तदहं चिन्तयामि कदाचित् न भविष्यति यतोहि भवान् चिन्तयामि भवान् किं बाल्यकालात् संस्कृतेन वदति वा बाल्यकालादेव पञ्चदशवर्षादेव आरब्धमस्ति ओ इदानीं चतुर्विंशवयस्क इदानीं चतुर्विंशवयस्क भवान्
О, тархи балья кала тева самскритена в явахарага криете. Санскритяна О, а асту, этот хайва, этот каранам, а вещам этот каранам. Ам чинти таванту бхаван на атидирга калам самскрита кшетре. Паранту иданим ту гьятам, иданим спаштам, я то хи пурвам мама ким нама ашчарья чекитага абхуам ахам катхам эша юва это дришам санскритена вадати. किंचित मॉडर्न परिवेशे अस्मि अतः तथा भवति। बहु सुंदर तर्हि किञ्चित् स्व इतिहासं स्व चरित्रं कथयतु एतत् भवान् भवतः परिवारे अपि संस्कृतज्ञाः सन्ति अथवा कथं केपि न सन्ति। तेषां कोऽपि व्यवहारः संस्कृते नास्ति, कोऽपि संस्कृतज्ञः नास्ति। आवंशात् अधुना यावत् केनापि संस्कृतं पठितम् इति मम तत्र स्मृतौ नास्ति। मम प्रवृत्तिः प्रथमा वर्तते। तदपि तत्र पितामही ईप्सति स्म अहम् अधिगच्छेयं संस्कृतम् इति, तदर्थं तया मां गुरुकुलं प्रति प्रेषितं। ततः अहं तत्र संस्कृते संलग्नः अस्मि। ओ सुंदरम तथापि सुंदरम एवं परंपरा वर्तते मम, यत्र संस्कृतिः संस्कारः संस्कृतं वा स्यात्। ओ अस्तु अस्तु तर्हि कस्मात् कालात् भवान् गुरुकुलं प्रविष्टवान् कस्मिन् अहं तत्र एकादश द्वादश वर्षीयो वा आसम् तत्काले। तर्हि इदानीं यावत् द्वादशवर्षाणि भवान् न द्वादश एतत् किं चतुर्दश प्रायः चतुर्दश अथवा ओ समीचीनं तर्हि गुरुकुले प्रथमां कति वर्षाणि गुरुकुले यापितवान् भवान् षड्वर्षाणि, पञ्चषड्वर्षाणि तत्र। षड्वर्षाणि एतत् गुरुकुलं नेपालदेशे नैव नैव, अत्रैव देहल्या। परन्तु भवान् नेपाल्या न सत्यं सत्यं, अहं नेपालीयः। वास्तविक नेपाल्या भवान् नेपाल परन्तु इदानीं दिल्ल्यां वासः देहल्या। सत्यं सत्यं। अस्तु तर्हि गुरुकुले गुरुकुलानन्तरं कथं भवान् कृतवान् किम् गुरुकुलानन्तरं स्वकीयम् अध्ययनं, स्वकीयं लेखनं, स्वकीयं चिन्तनं। लेखनं तु मया एक एक द्विवर्षाणि वा व्यतीतानि लेखनारम्भस्य, इत्युक्ते किम् तथा पूर्वं नासीत् लेखनं मम, द्विवर्षाणि एव जातानि। अस्तु अस्तु तदा अग्रे किं विश्वविद्यालये भवान् पठितवान् वा अथवा किम् दिल्ली विश्वविद्यालये MA। इदानीम् अधीयान् भवान् इदानीं तु अहं शिक्षाशास्त्रिणी वर्ते। शिक्षाशास्त्री इत्युक्ते तृतीयवर्ष अथवा का बि बेचलर् आफ् एजुकेशन्। बेच् अस्तु अहं किं प्रश् अहं तत् इतोपि सम्यक् न जानामि यतोहि अत्र अन्या व्यवस्था वर्तते अत एव तत् किञ्चित् प्रायेण तत्रापि व्यवस्था स्यात्, आमामां प्रायेण भिन्नापि व्यवस्था भवितुमर्हति। डिप्लोम् इत्युक्ते डिप्लोम् कोर्स् प्रायः इदानीम् नैव, डिप्लोमेटिक् कोर्स् नास्ति, रेगुलर् डिग्री अस्ति। बेचलर् अस्तु अस्तु बहु समीचीनं तत्र कस्मिन् विश्वविद्यालये भवान् पठति अत्र अहं तस्य विवरणं भवन्तं प्रति प्रेषयामि। अस्तु। अस्तु अस्तु कस्मिन् विषये विषयः न भवति तत्र, अध्यापनाय शिक्षां प्रदीयते तत्र। अध्यापनाय
अध्यापनाय शिक्षणं प्रदीयते। इत्युक्ते भवान् शिक्षका भवितुम् इच्छति? सत्यं सत्यं। ओ समीचीनं समीचीनं, बहु समीचीनं। एतादृशाः शिक्षकाः अतीव ओ किम् Стой, стой.